अद्य रामनवमी मम अग्रज रामनवमेः विषये वदति सर्वेऽपि शृण्वन्तु युगादिपर्वणः अनन्तरम् आगच्छति एतत् पर्व यत् अतिमुख्यं विद्यते अद्य आराष्ट्रं जनैः आचर्यते एतत् पर्व संस्कृते प्रादेशभाषासु च श्रीमद् रामायणस्य पारायणं श्रीरामस्य कथाश्रवणं नृत्यगीतवाद्यैः श्रीरामस्य आराधना च जनैः क्रियन्ते श्रीरामस्य प्रीत्यै दानधर्माणाम् आचरणं श्रेष्ठम् इति शास्त्रे उक्तम् अस्ति त्रेतायुगे रावणकुम्भकर्णादयः लोककण्टकाः राक्षसाः सज्जनानाम् उपद्रवं कुर्वन्ति स्म तेषां विनाशाय जगद्धिताय च श्रीरामः भूतले चैत्रे मासे शुक्ले पक्षे नवमे दिवसे पुनर्वसु नक्षत्रे अयोध्यायां दशरथस्य पुत्रः इव अवतीर्णः तस्य सर्वे गुणाः सर्वैः अनुकरणीयाः एवम् अस्य चरितं कः लिखितवान् इति जानासि वा सः आदिकविः इत्यपि विश्रुतः आम् अक्क अहं जानामि सः एव आदिकविः वाल्मीकिः खलु आम् अद्य श्रीमद् रामायणस्य पारायणमपि क्रियते रामायणग्रन्थः वेदेन समः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सम्मितं वेदः प्राचेतसा दासीत् साक्षाद् रामायणात्मना महर्षिः वाल्मीकिः वेदानाम् अर्थस्य विवरणायैव एवम् उपदेशं दत्तवान् वेदोपब्रह्मणार्थाय तावग्राहयत प्रभुः अतः विधिपूर्वकवेदपारायणेन यावत् फलं लप्स्यते तावदेव फलं श्रीमद् रामायणस्य पारायणादपि लप्स्यते यथा पारायणं श्रेष्ठं विद्यते तथैव श्रवणम् अपि श्रेष्ठम् अस्ति श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यमात्मनिवेदनम् एवं नवविधा भक्तिः अद्य सम्पूर्णविश्वं कोरोना विषाणोः प्रभावेण पीडितम् अस्ति तस्य नाशाय अद्य वयं सर्वेऽपि श्रीरामं प्रार्थयामः आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं